आख्यातं सर्वमेतत्ते यन्मां त्वं परिपुष्टवान् दमघोषसुतादीनां हरे सात्म्यपि विद्विषाम् एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्या वधो यत्रादिदैत्ययोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च यथाम्यं चास्य वैहरे सर्गस्थितप्ययेष्यस्य गुणकर्मानुवर्णनं परावरेषां स्थानानां कालेन व्यत्ययो महान् धर्मो भागवतानां च भगवान्येन गम्यते आख्यानेऽस्मिन् समानान्ता माध्यात्मिकमशेषतः य एतत् पुण्यमाख्यानं विष्णोर्वीर्योपबृंहितिं कृत्यैर्यच्छ्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतद्य आदिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयूथपवधं प्रयतः पठेत दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावमुकुता भयमेति लोकम् यूयं नृलोके बत भूरिभागा लोकं पुनाना मुनयोऽभियन्ते येषां गृहाणा वसतीत साक्षात् ऊढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमिज्ञ कैवल्यनिर्वाणसुखानुभूतिः प्रियहृदवः खलु मातुलेय आत्मा हणीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदता मे ससात्वतं पतिः स एष भगवन्नाज व्यतनोदविहतं यशः पुरा रुद्रस्य देवस्य मयेनानन्तमायिना राजोवाच कस्मिन् कर्मणि देवस्य मयोऽहं जगदीशितुः यथा चोपचिता कीर्तिः कृष्णेनानेन कथ्यताम् नारद उवाच निर्जिता असुरा देवैर्युध्यनेनोपबृंहते मायिनां परमाचार्यं मयं शरणमायुयुः स निर्माय पुरस्तिस्रो हेमीरोऽप्यायशिर्विभुः दुर्लक्ष्यापाय संयोगा दुर्वितर्क्यपरिच्छदाः ताभिस्ते सुरसेनान्यो लोकास्त्रीन् स्वेश्वरान् नृप स्मरन्तो नाशयाञ्चक्रुः पूर्ववैरमलक्षिताः ततस्तेषेश्वरा लोका उपासाद्येश्वरं विभो त्राहि नस्तावकान् देव विनष्टा स्त्रीपुरालयेः अथानुगृह्य भगवन्मा भेष्टेति सुरान् विभुः शरं धनुषि सन्धाय पुरे वस्त्रं व्यमुञ्चत ततोऽग्निवर्णा ईशव उत्पेतुः सूर्यमण्डलात् यथा मयूखसन्दोहा नादृश्यन्त पुरो यतः तैः स्पृष्टा व्यसवः सर्वे निपेतु स्म पुरोकसः तानानीय महायोगी मह्यकूपरसे क्षिपात् सिद्धामृतरसस्पृष्टा वज्रसारा महोजसः उत्तस्थुरमेघदलना वैद्युत्या इव वह्नयः विलोक्य भग्नसङ्कल्पं विमनस्कं वृषध्वजं तदायं भगवान् विष्णुस्तत्रोपायमकल्पयत् वत्स आसीत् तदा ब्रह्मा स्वयं विष्णुरयं हि गोः प्रविश्य त्रिपुरं काले रसकूपामृतं पपौ तेषु राह्यापि पश्यन्त न नन्येषे धन्विमोहिताः तद्विज्ञाय महायोगी रसपालनिदं जगौ स्वयं विशोकः शोकार्तान् स्मरन् देवगतिं च ताम् देवोऽसुरो नरो नन्यो वानेश्वरोऽस्तीह कश्चन आत्मनोऽन्यश्च वादिष्टं दैवेनापोहितुं द्वयोः अथासौ शक्तिभिश्वाभिः शम्भो प्राधानिकं व्यधात् धर्मज्ञानविरक्त्यर्थे तपो विद्याक्रियादिभिः रथं सूतं ध्वजं वाहन् धनुर्पर्मशराधियत् सन्नद्धो रथमास्थाय शरं धनुरुपाददे शरं धनुषि सन्धाय मुहूर्ते विजितीश्वरः ददाह तेन धनुर्भेद्या
हरोथ त्रिपुरो नृप दिवि दुन्दुभयो नेदुर्विमानशतशङ्कुलाः देवर्षि पितृसिद्धेशा जयेति कुसुमोत्करैः अवाकिरञ्जन्न गुर्हिष्टा न नितुश्चापश्चरो गणाः एवं दग्ध्वा पुरस्तिस्रो भगवान् पुरः नृप ब्रह्मादिभिः स्तूयमानः स्वधाम प्रत्यपद्यत एवं विधान्यस्य हरे स्वमायया विडम्बमानस्य निलोकमात्मनः वीर्याणि गीतान् ऋषिभिर्जगद्गुरोर्लोकान् पुनान्यान् परं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिरनारद संवादे त्रिपुरविजयो नाम दशमोऽध्यायः। अथैकादशोऽध्यायः। श्रीशुक उवाच श्रुत्वेहितं साधु सभाजितं महत्तमाग्रण्य उरुक्रमात्मनः युधिष्ठिरो दैत्यपतेर्मुदायुतः पप्रच्छ भूयस्तनयं स्वयं भुवः। युधिष्ठिर उवाच भगवन् श्रोतुमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुतं यत्पुमान् विन्दते परम् भवान् प्रजापते साक्षात् आत्मजः परमेष्ठिनः सुतानां सम्मतो ब्रह्मस्तपो योगसमाधिभिः नारायण परा विप्रा धर्मं गुह्यं परं विदुः करुणः साधवः शान्तस्त्वद्विधान तथा परे। नारद उवाच नत्वा भगवते जाय लोकानां धर्महेतवे वक्षे सनातनं धर्मं नारायणमुखाच्छ्रुतम् योऽवतीर्यात्मनोषेण दाक्षाण्यां तु धर्मतः लोकानां स्वस्तयेध्यास्ते ततो बदरिकाश्रमे धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतं च तद्विदां राजन् येन चात्मा प्रसीदते सत्यं दया तपः शौचं तितिक्षेक्षा शमोदमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आर्जवम् सन्तोषः समदृक्षेवा ग्राम्येहो परमः शनेः नृणां विपर्ययेहेक्षा मौनमात्मान् विमर्शनम् अन्नाद्यादेशं विभागो भूतेभ्यश्च यथार्हतः तेष्वात्मदेवता बुद्धिः सुतरां निषु पाण्डव श्रवणं कीर्तनं चास्य स्मरणं महतां गतेः सेवेज्यावनति दास्यं सख्यमात्मसमर्पण नृणामयं परो धर्मः सर्वेषां समुदाहृतः त्रिंशलक्षणवान् प्राज्ञन् सर्वात्मा येन तुष्यते संस्कारा यदविच्छिन्नाः स द्विजोज्जो जगामय इज्याध्ययनदानानि विहितानि द्विजन्मना जन्मकर्मावदातानां क्रियाश्चाश्रमचोदिताः विप्रस्याध्ययनादीनि षडन्यस्या प्रतिग्रह राज्ञो वृत्तिः प्रजा गोप्तुर्विप्रादवाकरादिभिः वैश्यस्तु वार्तावृत्तिश्च नित्यं ब्रह्मकुलानुगः शूद्रस्य द्विजशुश्रूषा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्राशालीना या वर्षिलोच्छन विप्रवृत्तश्चतुर्थेयं श्रेयसी चोत्तरोत्तरा जगन्यो नोत्तमां वृत्तिम् अनापदि भजेन्नरः निते राजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन प्रमृतेन वा सत्यानृताभ्यां जीवेत न स्ववृत्त्या कथञ्चन ऋतमुच्छशिलं प्रोक्तम् अमृतं यदयाचितं मृतं तु नित्ययान्त्याय स्यात् प्रमितं कर्षणं स्मृतं सत्यानृतं तु वाणिज्यं सवृत्तिर्नीचसेव्यनं वर्जयेत तां सदा विप्र राजन्यश्च सुगुप्सिता सर्ववेदमयो विप्रः सर्ववेदमयो नृपः
शमोदमस्तपः शौचं सन्तोषः क्षान्तिरार्जवम् ज्ञानं तयाच्युतमत्वं सत्यं च ब्रह्मलक्षणं शौर्यं वीर्यं धृतिस्तेजस्त्याग आत्मजयः क्षमा ब्रह्मण्यता प्रसादश्च रक्षा च क्षत्रलक्षणं देवगुर्वच्युते भक्तिस्त्रीवर्गपरिपोषणम् आस्तिक्यम् उद्यमो नित्यं वैपुणं वैश्यलक्षणम् शूद्रस्य सन्नतिः शौचं सेवा स्वामिन्यमायया अमन्त्रयज्ञो ह्यस्तेयं सत्यं गोविप्ररक्षणम् स्त्रीणां च पतिदेवानां तच्छुश्रूषानुकूलता तद्वन्धुष्वन्नुवृत्तिश्च नित्यं तद्व्रतधारणम् सम्मार्जनोपलेभाभ्यां गृहमण्डलवर्तने स्वयं च मण्डिता नित्यं परिवृष्टपरिच्छदा कामैरुच्चा वचैः साध्वी प्राश्रयेण दमेन च वाक्यैः सत्यैः प्रियैः प्रेम्णा काले काले भजेत्पते सन्तुष्टा लोलुपा दक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्या शुचिः स्निग्धा पतिं त्वपतितं भजेत् या पतिं हरिभावेन भजेत् श्रीरिव तत्परा हर्यात्मना हरिर्लोके पत्या श्रीरिव मोदते वृत्तिः संकरजातीनां तत्तकुलकृता भवेत् अचौराणाम् अपापानां त्यजान्ते वशायिनां प्रायः स्वभावविहितो नृणां धर्मो युगे युगे वेददृग्भिः स्मृतो राजन् प्रेत्यचेह च शर्मकृत् वृत्त्या स्वभावकृतया वर्तमानः स्वकर्मकृत् कृत्वा स्वभावजं कर्म शनैर्निर्गुणतामियात् उप्यमानं मुहुक्षेत्रं स्वयं निर्वीर्यतामियात् न कल्पते पुनः सूत्या उक्तं बीजं न नश्यते एवं कामाशयं चित्तं कामानामतिसेवया विरज्येत तथा राजन् अग्निवत्कामबिन्दुभिः यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णाभिव्यञ्जकं यदन्यत्रापि दृश्येत तत्तेनैव विनिर्दिशेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिर-नारद संवादे सदाचारनिर्णयो नामैकादशोऽध्यायः। अथ द्वादशोऽध्यायः। नारद उवाच ब्रह्मचारी गुरुकुले वसन्दान्तो गुरोर्हितम् आचरन् दासवन्नी च गुरो सुदृढसौहृदः सायं प्रातरुपासीत गुरवन्यर्गसुरोत्तमान् उभे सन्ध्ये च यद्वाग जपन् ब्रह्मसमाहितः छन्दांश्च धीयीत गुरोरा भूतश्चेत्सु यनन्त्रितः उपक्रमे वसाने च चरणो शिरसा नमेत् मेखलाजिनवांशांसि जटादण्डकमण्डलोन् बिभ्रियादुपवीतं च दर्भपाणिर्यथोदितम् सायं प्रातश्चरद्भैक्षं गुरवे तन्निवेदयेत् भुञ्जीत यद्यनुज्ञातो नो चेदुपवसेत् क्वचेत् सुशीलोमितभुगदक्षः श्रद्धधानो जितेन्द्रियः यावदर्थं व्यवहरेत श्रीषु स्त्रीनिर्जितेषु च वर्जयेत् प्रमदागाथं गृहस्थो बृहद्रद्दतः इन्द्रियाणि प्रमाथेनि हरन्त्यपि यतेर्मनः केशप्रसाधनोर्मर्दस्पनाभ्यञ्जनादिकं गुरुस्त्रीभिर्युवतिभिः कारयेनात्मनो युवा नन्वग्निः प्रमदा नाम धृतकुम्भसमः पुमान् सुतामपि रहो जह्या दन्यदा यावदर्थकृत् कल्पयित्वात्मना यावत् आभासदमीश्वरः द्वैतं तावन्न विरमेत ततो ह्यास्य विपर्ययः एतत्सर्वं गृहस्थस्य समाप्नातं यतैरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्य ऋतुगामिनः
अञ्जनाभ्यञ्जनोन्मर्दस्त्रयवलेखामिषं मधो स्रगन्धलेपलङ्कारान् यजेद्युज्ये धृता व्रताः उषेत्वैवं गुरुकुलै द्विजोधीत्यावबुध्य च त्रयीं सङ्गोपनिषदं यावदर्थं यथा बलं दत्त्वा वरमनुज्ञातो गुरोः कामं यदीश्वरः गृहं वनं वा प्रविशेत प्रव्रजेत् तत्र वा वसेत् अग्नो गुरावात्मनि च सर्वभूतेष्वधोक्षज भूते स्वधामभिः पश्येदप्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्गृहे चरन् विदितविज्ञानः परं ब्रह्मधिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान् यानातिष्ठन्मुनिर्गच्छे दृशिलोकमिहाञ्जसा न कृष्टपच्यमस्नीया दकृष्टं चाप्यकालतः अग्निपक्वमथामां वा अर्कपक्वमुताहरेत् वन्येश्चरुपरोडाशान् निर्वपेतकालचोदितान् लब्धे नवे पुराणं तु परित्यजेत् अज्ञर्थमेव शरणं मुटजम्बाद्रिकन्दरां शयेत् हिमवायग्निर्वर्षाकार्तपशाट्स्वयम् केशरोमनखस्मश्रु मलानि जटिलोद्धधत् कमण्डलवजिने दण्ड वल्कलाग्निपरिच्छदान् चरेद्वने द्वादशब्दान्नष्टो वा चतुरो मुनिः द्वावेकं वा यथा बुद्धिर्न विपद्येत कृच्छतः यदा कल्पः स्वक्रियायां व्याधिर्भिर्जरयाथवा आन्वीक्षिक्यां वा विद्यायां कुर्यादनशनादिकम् आत्मन्यग्निं समारोप्य सन्न्यस्याहं ममात्मतां कारणेषु नशेत् सम्यक् सङ्घातं तु यथार्हतः खेखानि वा योनिष्वा सांस्तेजस्युष्माणमात्मवान् अप्सुसृक्लेशमपूयानि क्षितोशेषं यथोद्भवम् वाचमग्नो स वक्तव्या इन्द्रे शिल्पं करावपि पदानि गत्या वयसि रत्योपस्थं प्रजापतो मृत्युपायुं विसर्गं च यथस्नानं विनिर्दिशेत् दिक्षु श्रोत्रं सनादेन स्पर्शमध्यात्मनि त्वच रूपाणि चक्षुषा राजन् ज्योतिष्यभिनिवेशयेत् अप्सु प्रेचत सा जिह्वां ह्रेयैर्घ्राणं क्षितोऽन्यसेत् मनोरथश्चेन्द्रे बुद्धिं बोध्ये कवौ परे कर्माण्यधात्मना रुद्रे यदहं ममता क्रिया सत्त्वेन चित्तं क्षेत्रज्ञे गुणैर्वैकारिकं परे अप्सुक्षितिमपो ज्योतिष् यदो वायो नभस्मुम कूटस्थे तच्च महति तदव्यक्तेक्षरे च तत् इत्यक्षरतयात्मानं चिन्मात्रमवशेषितं यात्वा द्वयोऽथ विरमेद दग्धयो निरिवानलः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिरनारद संवादे सदाचारनिर्णयो नाम 12ोऽध्यायः। अथ 13ोऽध्यायः। नारद उवाच कल्पस्त्वैवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपक्षे चरेन्महीं बिभ्र्याद्यद्यशो वासः कोऽपि नाच्छादनं परं त्यक्तं न दण्डलिङ्गान्दे व्रण्यत्किञ्चिदनापदि एक एव चरेद्भिक्षुर् आत्मा रामो नपाश्रयः सर्वभूतसुहृच्छान्तो नारायणपरायणः पश्येदात्मन्यतो विश्वं परे सदसतोऽव्यये आत्मनं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयोः सन्धा वात्मनो गतिमात्मदृक् पश्यन् बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्दे ध्रुवं मृत्युम् अध्रुवं वास्य जीवितं कालं परं प्रतिक्षेत भूतानां प्रभवाप्ययम् नासच्छास्त्रेषु सज्जेत नोपजीवेत जीविकाम्
वादवादास्त्यजेत्तर्कान् पक्षं कं च न संश्रयेत् न शिष्याननुबध्नीत ग्रन्थान्नैवाभ्यसेत् बहून् न व्याख्यामुपयुञ्जीत नारम्भानारभेत् क्वचेत् न यतेष्ट्राश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रियादुतवा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्युन्मत्तबालवत् कविर्मूकवदात्मानं सदृष्ट्या दर्शयेन्नृणाम् अत्राप्युदाहरन्तीमितिहासं पुरातनं प्रहादस्य च संवादं मुनेराजगरस्य च तं शयानं धरोपस्थे कावेर्यां सह्यसानुनि रजस्वलेस्तनूदेशे निगूढामलतेजसम् ददर्श लोकान् विचरन् लोकतत्त्ववित्सया वृतो मात्यः कतिपयैः प्रह्लादो भगवत्प्रियः कर्मणा कृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनां यं वै योऽसावीति न वेति च तं नत्वार्भर्यच्च विधिवत् पादयो शिरसा स्पृशन् विवित्सुरतमप्राक्षीन् महाभागवतोऽसुरः विभर्षिकायं पीबानां सद्यमो भोगवान्यथा वित्तं चैवोद्यमवतां भोगो वित्तवतामिह भोगिनां खलु देहोऽयं पीबा भवति नान्यथा न ते शयानस्य निरुद्यमस्य ब्रह्मन्नुहार्थो यत एव भोगः अभोगिनोऽयं तव विप्रदेहः पीवा यदस्तद्वद न क्षमं चेत् कविः कल्पो निपुणदृक् चित्रप्रियकथः समः लोकस्य कुर्वतः कर्म शेषे तद्वीक्षितापि वा नारद उवाच स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याः तद्वागमृतयन्त्रितः ब्राह्मण उवाच वेदेदमसुरश्रेष्ठ भवानन्वयात्सम्मतः इहो परमयो नृणां पदान्यध्यात्मचक्षुषा यस्य नारायणो देवो भगवान् हृद्गतः सता भक्त्या केवलया ज्ञानं धुनोति ध्वान्तमर्कवत् अथापि ब्रूमहे प्रश्नात् तव राजन्यथा श्रुतं संभावनीयो हि भगवान् आत्मनः शुद्धिमिच्छतां तृष्णया भगवाहिन्या योग्यः कौमेरपूरया कर्माणि कार्यमाणोऽहं नानायोनिषु योजिताः यदृच्छया लोकमिमं प्रापितः कर्मभिभ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च अत्रापि दम्पतीनां च सुखायान्यानुपत्तये कर्माणि कुर्वतां दृष्ट्वा निवृत्तोऽस्मि विपर्ययम् सुखमस्यात्मनो रूपं सर्वेहोपरतिस्तनुः मनः संस्पर्शजान् दृष्ट्वा भोगान् स्वप्स्यापि संविशन् इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वैपुमान् विचित्रामसति द्वैते घोरामाप्नोति संसृतिम् जलं तदुद्भवैश्छन्नं हित्वाज्ञो जलगाम्यया मृक्तृष्णामुपधावेद यथान्यत्रार्थदृक्स्वतः देहादिभिर्देवतन्त्रैरात्मनः सुखमीहतः सुखात्ययं चानिशस्य क्रियामोघा कृताः आध्यात्मिकादिभिर्दुःखैर्विमुक्तस्य कर्हिचित् मर्त्यस्य कृच्छोपनतैरर्थः कामः क्रियेत किम् पश्यामि धनिनां क्लेशं लुब्धानामजितात्मनां भयादलब्धनिद्राणां सर्वतोऽभिवशङ्किनां दाजतश्चोरतः शत्रोः स्वजनात् पशुपक्षितः अर्थिभ्यः कालतः स्वस्मान् नित्यं प्राणार्थवद्भयम् शोकमोहभयक्रोध रागक्लेब्यश्रमादयः यन्मूलास्युनृणां जह्यात् स्पृहां प्राणार्थयोर्बुधः मधुकारमहासर्पौ लोकेऽस्मिन्नो गुरुत्तमौ वैराग्यं परितोषं च प्राप्ता यद्दीक्षया वयम् विरागः सर्वकामेभ्यः
शिक्षितो मे मधुव्रतात् कृच्छ्राप्तं मधुवद्वित्तं हत्वाप्यन्यो हरेत्पतेम् अनीहः परितुष्टात्मा यदृच्छोपनदातः नो चेच्छये बह्वहाने महाहीरिव सत्त्ववान् क्वचिदल्पं क्वचित् भूरि भुञ्जेन्नं स्वाद्वस्वादु वा क्वचित् भूरि गुणोपेतं गुणहीनमुत क्वचित् श्रद्धयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भुक्त्वा कस्मिंश्चित् दिवानक्तं यदृच्छया क्षोमं दुकूलमजिनं चीरं वल्कलमेव वा वसेन्यद्यपि सम्प्राप्तं दिष्टभुक्तुष्टधीरहं क्वचिच्छयेधरोपस्थे तृणपर्षास्म भस्मसु क्वचित् प्रसादपर्यङ्के कशिपो वा परेच्छया क्वचित् स्नातोऽनुलिप्ताङ्गः सुवासहस्राम्यलङ्कृतः रथे भाष्वैश्चरे क्वापि दिग्वासाग्रहवद्विभो नाहं निन्दे न च स्तौमि स्वभावविषमं जनम् एतेषां श्रेय आशेसे उतैकाम्यं महात्मनि विकल्पं जुहुयाच्चित्तौ तां मनस्यर्थविभ्रमे मनोवैकारिके हुत्वा तन्मायायां जुहोत्यनु आत्मानुभूतौ तां मायां जुहुयात सत्यदृङ्मुनिः ततो निरीहो विरमेद स्वानुभूत्यात्मनि स्थितः स्वात्मवृत्तं मयित्थं ते सुगुप्तमपि वर्णितं व्यपेतं लोकशास्त्राभ्यां भवानी भगवत्परः नारद उवाच धर्मं पारमहंसं वै मुनेः श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीता आमन्त्र्य प्रययो गृहम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिरनारद संवादे यतिधर्मे त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। युधिष्ठिर उवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा याति देवर्षे ब्रूहि मादृशो गृहमूढधिः। नारद उवाच गृहेष्वस्थितो राजन् क्रियायाः कुर्वन् गृहोचिताः वासुदेवार्पणं साक्षात् उपासीत् महामुनीन् शृण्वन् भगवतो भीक्ष्णम् अवतारकथामृतं सद्धदानो यथा कालम् उपशान्तजनभृतः सत्सङ्गाच्छनके सङ्गम् आत्मा जायतमजादिषु विमुच्येन्मुच्यमानेषु स्वयं स्वप्नवदुत्थितः यावदर्थमुपासीनो देहे ज्ञेहे च पण्डितः विरक्तो रक्तवत्तत्र नृलोके नरतां न्यसेत् ज्ञातयः पितरौ पुत्रा भ्रातरः सुहृदो परे यद्वदन्ति यदिच्छन्ते चानुमोदते निर्ममः दिव्यं भौमं चान्तरिक्षं वित्तमच्युत निर्मितं तत्सर्वमुपभुञ्जान एतत् कुर्यात् स्वतो बुधः यावद्ध्रियते जठरं तावस्त्वं हि देहिनाम् अधिकं योऽभिमन्येत सस्तेनो दण्डमर्हति मृगोष्ठखरमर्काखो सरीसृप्खगमक्षिकाः आत्मनः पुत्रवत् पश्येत् तैरेषामन्तरं क्रियात् त्रिवर्गं नातिकृच्छ्रेण भजेत गृहमेध्यपि यथा देशं यथा कालं यावत्तेवोपपादितम् आश्वाघान्ते वसायिभ्यः कामान् संविभजेत यथा अप्येकामात्मनोदारां नृणां सत्त्वग्रहो यतः जह्यादयदर्थे स्वप्राणान् हन्याद वा पितरं गुरुं तस्यां त्वं स्त्रियां जह्यात् यस्तेन ह्यजितोज्जितः कृमिविड्भस्मनिष्ठान्तं क्वेदं तुच्छं कलेबरं क्व तदीयरतिर्भार्या क्वायामात्मानभश्छदिः सिद्धिर्यज्ञावशिष्टार्थेः कल्पयेद्वृत्तिमात्मनः शेषेस्त्वं त्यज्जन् प्राज्ञः पदवीं महताम्यात् देवान्निषेन्निभूतानि पितॄनात्मनवन्वः सवृत्त्यागतवित्तेन यजेत पुरुषं पृथक् यः हर्यात्मोऽधिकाराद्यः सर्वाशिर्यज्ञसम्पदः
वैतानिकेन विधिना अग्निहोत्रादिना यजेत् न ह्यग्निमुखतो यं वै भगवान् सर्वयज्ञभोक् इत्येजः हविषा राजन् यथा विप्रमुखे हुते तस्माद् ब्राह्मणदेवेषु मर्त्यादिषु यथार्हतः तैस्तेः कामेर्यजस्वैन क्षेत्रज्ञं ब्रह्मणा ननु कुर्यादापरपक्षीयं मासि पौष्ठपदे द्विजः श्राद्धं पित्रोर्यथा वित्तं तद्बन्धूनां च वित्तवान् अयने विषुवे कुर्यात् व्यतिपाते दिनक्षये चन्द्रादित्योपरागे च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्यामथ कार्तिके चतस्रिव्यप्यष्टकासु हेमन्ते शिशरे तथा माघे च सितसप्तायां मघाराकासमागमे राकया चानुमत्या वा मार्षक्षाणि युतान्यपि द्वादश्यामनुराधा स्यात् श्रवणस्त्रिस्तत्र उत्तराः तिसृष्वेकादशी वासु जन्मर्क्षत्रोणयोगयुक् त एते श्रेयसः काला नृणां श्रेयो विवर्धनाः कुर्यात् सर्वात्मनैतेषु श्रेयो मोघं तदायुषः एषु स्नानं जपो होमो व्रतं देवद्विजार्चनं पितृदेवनिभृतेभ्यो यद्दत्तं तद्धयनस्वरम् संस्कारकालो जायाय अपत्यस्यात्मनस्तथा प्रेतसंस्थामृताहश्च कर्मण्यभ्युदये नृप अथ देशान् प्रवक्ष्यामि धर्मादिश्रेय आवहान् स वै पुण्यतमो देशः सतपात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेत्तचराचरं यत्र ब्रह्माण्डकुलं तपो विद्यादयान्वितं यत्र यत्र हरेर्रर्चा स देशः श्रेयसां पदं यत्र गङ्गादयो नद्यः पुराणेषु च विश्रुतः सन्द्रासी पुष्करादीनि क्षेत्रण्यार्हाश्रितान्युत कुरुक्षेत्रं गयशिरः प्रयागः पुलहाश्रमः नैमिषं फाल्गुनं सेतुः प्रभासोऽथ कुशस्थली वाराणसी मधुपुरी पम्पा बिन्दुसरस्तथा नारायणाश्रमो नन्दा सीतारामश्रमादयः सर्वे कुलाचला राजन् महेन्द्रं मलयादयः एते पुण्यतमा देशा हरेरर्चाश्रिताश्च ये एतान् देशान् निषेवेते श्रेयस्कामो ह्यभीक्षणशः धर्मो ह्यत्रे हितः पुंसां सहस्राधिफलोदयः पात्रं तत्र निरुक्तं वै कविभिः पात्रवित्तमेः हरिरेवैक उर्वीश यन्मयं वै चराचरं देवर्ष्यहत्सु वे सत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मतः पात्रतयाच्युतः जीवराशिभिराकीर्ण आण्डकोशाङ्घ्रिपो महान् तन्मूलत्वादच्युतेत्यज्य सर्वजीवात्मतर्पणम् पुराण्यनेन सृष्टानि नितिर्यगृषिदेवताः शेते जीवेन रूपेण पूरुषे पुरुषो ह्यशौ तेष्वेषु भगवान् जन्स्था तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषो यावानात्मा यथेयते दृष्ट्वा तेषां मिथो नृणाम् अवज्ञानात्मतां नृप प्रेतादिषु हरेरर्चा क्रियाये कविभिः कृताः ततोर्चायां हरिं केचित् संश्रद्धाय सपर्यया उपास्तापि नार्थदा पुरुषद्विषाम् पुरुष्वेष्वपि राजेन्द्र सुपात्रं ब्रह्मणं विदुः तपसा विद्यया तुष्ट्या धत्ते वेदं हरेस्तनुम् नन्वस्य ब्राह्मणा राजन् कृष्णस्य जगदात्मनः पुनन्तः पादरजसा त्रिलोकीं दैवतम् अहत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे सदाचारनिर्णयो नाम 14ोऽध्यायः। अथ 15ोऽध्यायः। नारद उवाच कर्मनिष्ठा द्विजः केचित् तपोनिष्ठा निपापरे स्वाध्यायेऽन्ये प्रवचने ये किञ्चिज्ञानयोगयोः ज्ञाननिष्ठाय देयानि कव्यान्यान्यन्तमिच्छता
दैवे च तद्भावे स्यादितरेभ्यो यथार्हतः द्वौ देवै पितृकार्यत्रे नैकेकम् उभयत्र वा भोजयेत्सु समृद्धोऽपि श्राद्धे कुर्यान्न देशकालोचितः श्रद्धा द्रव्यपात्राहणानि च सम्यक् भवन्ति नैतानि विस्तरात् स्वजनार्पणात् देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं श्रद्धया विधिवत्पात्रे न्यस्तं कामधुपक्षयम् देवर्षि पितृभूतेभ्यः आत्मने स्वजनाय च अन्नं संविभ्यजन् पश्येत् सर्वं तत्पुरुषात्मकं न दद्यादामिषं श्राद्धे न चाद्यद्धर्मतत्त्ववेत् मुन्यन्ने स्यात्परा प्रीतिर्यथा न पशुहिंसया नैतादृशः परो धर्मो नृणां सद्धर्ममिच्छतां न्यासो दण्डस्य भूतेषु मनोवाक्वयजस्य यः एके कर्ममयान्यज्ञान् ज्ञानिनो यज्ञवित्तमाः आत्मसंयमनेनीहा जुह्वति ज्ञानदीपिते द्रव्ययज्ञैर्यक्ष्माणं दृष्ट्वा भूतानि बिभ्यते एष मा करुणो हन्यात् तज्ञो ह्यत्सुप्रीतध्रुवम् तस्मादेवोपपन्नेन मुन्यन्नेनापि धर्मवेत् सन्तुष्टो हरः कुर्यान् नित्यनैमित्तिकीः क्रियाः विधर्मः परधर्मश्च आभास उपमाचलः अधर्मशाखा पञ्चेम धर्मज्ञो धर्मवत् त्यजेत् धर्मबाधो विधर्मः स्यात् परधर्मोऽन्यचोदितः उपधर्मस्तु पाखण्ड दम्भो वा शब्दविच्छलः यस्त्विच्छया कृतः पुंभिराभासो ह्यश्रमात् पृथक् स्वभावविहितो धर्मः कस्य नेष्टः प्रशान्तये धर्मार्थमपि नेहेत यत्रार्थं वा धनोद्धनम् अनिहानिहमानस्य महाहेरिव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मारामस्य यत् सुखम् कुतस्तत्कामलोभेन धावतोऽर्थे हयादिशः सदा सन्तुष्टमनसः सर्वः सुखमयादिशः शर्कराकण्टकादिभ्यो यथोपानत्पदः शिवम् सन्तुष्टः केन वा राजन् वर्तेतापि वारिणा औपस्थ्यज्यैव कार्पण्याद्गृहपालायते जनः अन्तुष्टस्य विप्रस्य तेजो विद्या तपो यशः स्रवन्तीन्द्रियलोल्येन ज्ञानं चैवावकीर्यते कामश्यान्तं नक्षत्रेभ्यां क्रोधस्येतत्फलोदयात् जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः पण्डिता वाहवो राजन् बहुज्ञासंयच्छिद्दः सदसस्पतयोऽप्येके असन्तोषात्पतन्त्यधः असङ्कल्पा जयेत्कामं क्रोधं कामविवर्जनात् अर्थानर्थेक्षया लोभं भयं तत्त्वावमर्शनात् आन्वीक्षिक्या शोकमहो दम्भं महदुपासया योगान्तरायान्मोनेन हिंसाकायाद्यनीहया कृपया भूतजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिषेवया रजस्तमश्च सत्त्वेन सत्त्वं चोपशमेन च एतत्सर्वं गुरो भक्त्या पुरुषोऽहञ्जसा जयेत् यस्य साक्षात् भगवते ज्ञानदीपप्रदे गुरो मर्त्या सद्धि श्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानः पुरुषेश्वरः योगेश्वरैर्विमिर्याङ्ग त्रिलोकोऽयं मन्यते नरम् षड्वर्गसंयमेकान्तः सर्वानियमचोदनाः तदन्ता यदि नो योगान् आवहेयुः श्रमावः यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रते अनर्थाय भवेयुस्ते पूर्तमिष्टं तथा सतः यश्चित्तविजये यत्तः ह्यानिसङ्गोपरिग्रहः एको विविक्तशरणो भिक्षुर्भिक्षामिताशनः देशेषु च समे राजन् संस्थाप्यासनमात्मनः स्थिरं समं सुखं तस्मिन् नाशीतजर्वङ्ग ओमिति
प्राणापानो सन्निरुध्यात् पूरकुम्भकरे चके यावन्मनस्त्यजेत् कामन् स्वानासाग्रनिरीक्षणः यतो यतो निःसरति मनः कामहतं भ्रमात् ततस्तत् उपाहृत्य हृदि रुन्ध्याच्छनेर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पपीयसा यते अनिशं तस्य निर्वाणं यात्यनिन्धनवह्निवत् कामादिभिरनाविद्धं प्रशान्ताखिलवृत्तियत् चित्तं ब्रह्मसुखस्पृष्टं नैवोतिष्ठेत कर्हिचित् यः प्रव्रज्य गृहात् पूर्वं त्रिवर्गावपनात् पुनः यदि सेवेत तान् भिक्षुः स वैवान्तास्य पत्रपः यः स्वेदेहस्मृतो नात्मा मर्त्यो विट्कृम्भस्मशात् त एनमात्मसात् कृत्वा श्लाघयन्ति ह्यसत्तमाः गृहस्थस्य क्रियात्यागो व्रतत्यागो वटोरपि तपस्विनो ग्रामसेवा भिक्षोरिन्द्रियलोलता आशमापसदाह्येते खल्वासमविडम्बकाः देववायाविमूढास्तान् उपेक्षेतानुकम्पया आत्मानं चेदविजानीयात् परं यानधुताशयः किमिच्छन् कस्य वा हेतुर्देहं पुष्णाति लम्पटः आहुः शरीरं रथमिन्द्रियाणि हयानभीषूनमन इन्द्रियेशं वर्त्मानि माताधिषणां च सूतं सत्त्वं बृहद्बन्धुरमीशशिष्टम् अक्षं दशप्राणमधर्मधर्मो चक्रेऽभिमानं रथिनं च जीवं धनुर्हितस्य प्रणवं पठन्ति शरं तु जीवं परमेव लक्ष्यम् रागो द्वेषश्च लोभश्च शोकमोहो भयं मदः मानोपमानोऽसूया च माया हिंसा च मत्सरः रजः प्रमादः क्षुद्निद्रा सत्रवस्त्वेवमादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचित् यावन्निकायर्थमात्मवशोपकल्पं धत्ते गरिष्ठचरणार्चनया निशातम् ज्ञानासिमच्युतबलो दधदस्तशत्रुः स्वाराज्यतुष्ट उपशान्त इदं विजह्यात् नो चेत् प्रमत्तमसदिन्द्रियवाजिसूता नित्योत्पथं विषयदस्युषु निक्षिपन्ति ते दस्यवसः यसु तममुं तमोन्धे संसारकूप उरुमृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तते प्रवृत्तेन निवृत्तेनाश्नुते मृतम् हिस्त्रं द्रव्यमयं काव्यम् अग्निहोत्राद्यशान्तिदम् दर्शशश्च पूर्णमासश्च चातुर्मास्यं पशुः सुतः एतदिष्टं प्रवृत्ताख्यं हुतं प्रहुतमेव च पूर्तं सुरालया राम कूपाजिव्यादिलक्षणम् द्रव्यसूक्ष्मविपाकश्च धूमो रात्रिरपक्षयः अयनं दक्षिणं सोमो दर्श ओषिधिविरुधः अन्नं रेत इति क्मेश पितृयानं पुनर्भवः एकैकस्येनानुपूर्वं भूत्वा भूत्वेह जायते निषेकादिश्मशानन्तेः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियायज्ञान् ज्ञानदीपेषु जुह्वति इन्द्रियाणि मनुष्युर्मो वाचि वैकारिकं मनः वाचं वर्णसमाम्नाये तमोङ्कारे स्वरे न्यसेत् ओङ्कारं बिन्दौ नादे तं तं तु प्राणे महत्यमुम् अग्निः सूर्यो दिवा प्राण शुक्लो राकोत्वरं स्वराट् विश्वश्च तैजसः प्राज्ञस्तूर्य आत्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मजायुक्तशान्तात्मा
ह्यत्मास्थो न निवर्तते य एते पितृदेवानाम् अयने वेद निर्मिते शास्त्रेण चक्षुषा वेद जनस्थोऽपि न मुह्यते आदावन्ते जनानां सत् बहिरन्तः परावरम् ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिस्स्वयं स्वयम् आबाधितोऽपि ह्याभासो यथा वस्तुतया स्मृतः दुर्घटत्वादेन्द्रियकं तद्वदर्थविकल्पितम् चित्यादीनामिहार्थानां छाया न कथमापि न संघातो विकारोऽपि न पृथङ्नान्वितो मृषा धातवो वयवित्वाच्च तन्मात्रा वयवैर्विना न शुर्ह्य सत्यवयविन्न यसन्न वयवोऽनन्तः स्यात् सादृश्यभ्रमस्तावत् विकल्पे सति वस्तुनः जागत्स्वापो यथा स्वप्ने तथा विधिनिषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्तयन् स्वानुभूत्येह स्त्रीस्वप्नाधुनुते मुनिः कार्यकारणवस्त्वैक्य मर्शनं पटतन्तुवत् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणम् मनोवाक्तानुभीः पार्थ क्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनाम् अन्येषां सर्वदेहिनां यत्स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद् यस्य वाणि शुद्धं स्यात् येन यत्र यतो नृप स तेनेहेत कर्माणि नरो नान्यैरनापदि ऐतैरन्यैश्च वेदोक्तैर्वर्तमानः स्वकर्मभिः गृहेऽप्यस्य गतिं यायात् राजंस्तद्भक्तिभाङ्नरः यथा हि यूयं नृपदेवदुस्त्यज आदाब्गणादुत्तरतात्मनः प्रभो यत्पादपङ्कद्रुहसेवया भवान् हासिन्निर्जितदिग्गजः क्रतून अहं पुरा भवं कश्चित् गन्धर्व उपबर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपपेशलमाधुर्य सौगन्ध्यप्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटः एकदा देवसत्रे तु गन्धर्वाप्सरसां गणाः उपहूता विश्वसृग्भिर्हरिगाथोपगायने अहं च गायस्तद्विदान् स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वसिजस्तन्मे हेलनं ते पुरोजसा याहि त्वं सुद्रतामाशु नष्टश्रीः कृतहेलनः तावद्यास्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुसङ्गेण प्राप्तोऽहं ब्रह्मपुत्रताम् धर्मस्ते गृहमेधीयो वर्णितः पापनाशनः गृहस्थो येन पदवीमञ्जसा न्यासिनामियात् यूयं नृलोके बत भूरिभागा लोकं पुनानामुनयोऽभियन्ति येषां गृहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेय आत्मार्हणीयो विधिकृत् गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितम् मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष सत्त्वतां पतिः। श्रीशुक उवाच
इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजयामास सुप्रीतः कृष्णं च प्रमविह्वलः कृष्णपार्थावुपामन्त्र्य पूजितः प्रययो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थ परमविस्मितः इति दाक्षायणीनां ते पृथक् वंशाः प्रकीर्तिताः देवासुरमनुष्याद्या लोका यत्र चराचराः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसहस्र्यां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पञ्चदशोऽध्यायः इति सप्तमः स्कन्धः समाप्तः। हरिः ओं तत्सत्। ॐ श्री परमात्मने नमः। श्रीमद्भागवतम् अष्टमः स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच स्वायम्भुवस्येह गुरो वंशोऽयं विस्ताराच्छ्रुतः यत्र विश्वसृजां सर्गो मनूनन्यान् वदस्वनः यत्र यत्र हरेर्जन्म कर्माणि च महीयसः गृह्णन्ति कवयो ब्रह्मस्तानि नो वद शृण्वताम् यद्यस्मिन्नन्तरे ब्रह्मन् भगवान् विश्वभावनः कृतवान् कुरुते कर्ता ह्यतीतेनागतेऽद्य वा। ऋषिरुवाच मनवोऽस्मिन् व्यतीतः षट् कल्पे स्वायम्भुवादयः आद्यस्ते कथितो यत्र देवादीनां च सम्भवः आकूत्यां देवहूत्यां च दुहित्रोस्तस्य वै मनोः धर्मज्ञानोपदेशार्थं भगवान् पुत्रतां गतः कृतं पुरा भगवतः कपिलस्यानुवर्णितम् आख्यास्ये भगवान् यज्ञो यच्चकार कुरुद्वः विरक्तः कामभोगेषु शतरूपापतिः प्रभु विसृज्य राज्यं तपसे सभार्यो वनमाविशत् सुनन्दायां वर्षशतं पदैकेन भुवं स्पृशन् तप्यमानस्ततो घोरम् इदमन्वाह भारत। मनुरुवाच येन चेतयते विश्वं विश्वं चेतयते नयं यो जागर्ति शयानेऽस्मिन् नायं तं वेद वेदसः आत्मा वास्यमिदं विश्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मां गृधः कस्य स्विद्धनम् यं न पश्यति पश्यन्तं चक्षुर्यस्य न रिष्यति तं भूतनिलयं देवं सुपर्णमुपधावत न यस्याद्यन्तो मध्यं च स्वः परो नान्तरं बहिः विश्वस्यामूनि यद्यस्मात् विश्वं च तदितं महत् स विश्वकायः पुरहूत ईशः सत्यस्वयं ज्योतिरजः पुराणः धत्तेस्य जन्माद्यजयात्मशक्त्या तां विद्ययोदस्य निरीह आस्ते अथाग्रे ऋषयः कर्माणि हन्ते कर्म हेतवे ईहमानो हि पुरुषः प्रायो नीहां प्रपद्यते ईहते भगवानीशो न हि तत्र विसज्जते आत्मलाभेन पूर्णार्थो नावसीदन्ति येनुतम् तमीहमानं निरहङ्कृतं बुधं निराशिषं पूर्णमनन्यचोदितं नृच्छिक्षयन्तं निजवर्त्मसंस्थितं प्रभुं प्रपद्येऽखिलधर्मभावनम्। श्रीशुक उवाच इति मन्त्रोपनिषदं व्याहरन्तं समाहितं दृष्ट्वा सुरायातुधाना
जग्धुमभ्यद्रवन् क्षुधा तांस्तथा वसितां वीक्ष यज्ञः सर्वगतो हरिः यामेः परिवृतो देवैर्हत्वा शासतत्रिविष्टपम् स्वारोचिषे द्वितीयस्तु मनुरग्निः सुतोऽभवत् जुमत्सुषेण रोचिस्मत् प्रमुखास्तस्य चात्मजाः तत्रेन्द्रो रोचनस्त्वासीत् देवाश्च दूषितादयः ऊर्जस्तम्भादयः सप्त ऋषयो ब्रह्मवादिनः ऋषेस्तु वेदशिरसस्तु शिता नाम पत्न्यभूत् तस्यां जज्ञे ततो देव विभुरित्यभिविश्रुतः अष्टाशीत्यसहस्राणि मुनयो ये धृतव्रताः अन्वशिक्षन् व्रतं तस्य कौमारब्रह्मचारिणः तृतीय उत्तमो नाम प्रियव्रतसुतो मनुः पवनः सृञ्जयो यज्ञ होत्राद्यास्तत्सुता नृप वसिष्ठतनयः सप्त ऋषयः प्रमदादयः सत्या वेदश्रुता भद्रा देवा इन्द्रस्तु सत्यजेत् धर्मस्य सुनृतायां तु भगवान् पुरुषोत्तमः सत्यसेन इति ख्यातो जातः सत्यव्रतैः सह सोनृतव्रतदुःशीला नशतो यक्षराक्षसान् भूतद्रोहो भूतगणास्ववधीत सत्यजित्सखः चतुर्थ उत्तमभ्राता मनुर्नाम्ना च तामसः पृथोख्यातिर्नरः केतुर् इत्याद्या दश तत्सुताः सत्यका हरयो वीरा देवास्त्रिशिख ईश्वरः ज्योतिर्धामादयः सप्त ऋषियस्तामसेन्तरे देवा वैधृतयो नाम विधृतेस्तनया नृप नष्टः कालेन येर्वैदा विधृतः स्वेन तेजसा तत्रापि यज्ञे भगवान् हरिण्यां हरिमेधसः हरिरित्याधितो येन गजेन्द्रो मोचितो ग्रहात् राजोवाच बादरायण एतत्ते श्रोतुमिच्छामहे वयम् हरिर्यथा जगत्पतिम् ग्राहग्रस्तममुमुचत् तत्कथासु महत्पुण्यम् धन्यम् स्वस्त्ययनम् शुभम् यत्र यत्रोत्मश्लोक भगवान् गीयते हरिः सूत उवाच परीक्षितैवं स तु बादरायणिः प्रायोपविष्टेन कथासु चोदितः उवाच विप्राः प्रतिनन्द्य पार्थिवं मुदा मुनीनां सदसि स्म शृण्वताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टस्कन्धे मन्वन्तरानुचरिते प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच आसीत् गिरिवरो राजन् त्रिकूट इति विश्रुतः क्षीरोदेनावृतः श्रीमान् योजनायुतमुत्सितः तावता विस्तृतः पर्यक् त्रिभिः शृङ्गे पयोनिधिं दिशाखं रोचयन्नास्ते रोप्याय स हिरण्मये अन्यश्च कुकुभः सर्वा रत्नधातु विचित्रिते नानाद्रुमलता गुल्मैर्निघोषैर्निर्झराम्भसाम् स चावनिज्यमानाङ्घ्रिः समन्तात्पय ऊर्मिभिः करोति श्यामलां भूमिं हरिन्मर्कतास्मभिः सिद्धचारण गन्धर्व विद्याधर महोरगेः किन्नरैरप्सरोभिश्च क्रीडभिर्जुष्टकन्दरः यत्र सङ्गीतसन्नादैर्नदद्गुहमर्षया अभिगर्जन्ति हरयः श्लाघिनः परशङ्कया नानारण्यपशुव्रात शङ्कुलद्रोण्यलङ्कृतः चित्रद्रुमसुरोद्यान कलकण्ठविहङ्गमः सरित्सरोभिरच्छोदः पुलिनेर्मणिबालुके देवस्त्रीमज्जनामोद
सौरभाबलनिलैर्युतः तस्य द्रोण्यां भगवतो वरुणस्य महात्मनः उद्यानमृतुमन्नाम आक्रीड्यं सुरयोषिताम् सर्वतोऽलङ्कृतं दिव्यैर्नित्यं पुष्पफलद्रुमैः मन्दारैः पारिजातैश्च पाटलाशोकचम्पकैः चूतैः प्रियालैः पनसैर्राम्रैर्राम्रातकैरपि प्रमुखैर्नालिकैरश्च खर्जूरैर्बीजपूरकैः मधुकैः शालतालैश्च तमालैरसनार्जुनैः अरिष्टोदुम्बरप्लक्षैर्वटे किंशुकचन्दनैः पिचुमन्दैः कोपितारैः सरलैः सुरदारुभिः द्राक्षेक्षुरम्भाजम्बुर्बिबदर्यक्षाभयामलैः बिल्वैः कपित्थैर्जम्बीरैर्वृतो भल्लातकादिभिः तस्मिन् सरःसु विपुलं लसत्काञ्चनपङ्कजम् कुमुदोत्पलकल्हार शतपत्रश्रियोर्जितम् मत्तषट्पदनिर्घुष्टम् शकुन्तैश्च कलस्वनेः हंसकारण्डवाकीर्णम् चक्राभयसारसैरपि जलकुकुट्टको यष्टीदात् यूहकुलकूजितम् मत्यश्च कच्छपसञ्चार चलत्पद्मरजः पयः कदम्बवेतसलन नीपमञ्जुलकैर्वृतम् कुन्दः कुरबकाशोकैः शीरिषः कुटजेङ्गुदैः कुब्जकैः स्वर्णयूथिभिर्नागपुत्रागजातिभिः मल्लिकाशतपत्रैश्च माधवीजालकादिभिः शोभितं तीरजैश्चार्यैर्नित्यर्तुभिरलं द्रुमेः तत्रैकदा तद्गिरिकाननाश्रय करेणुभिर्वारणयूथपश्चरन् सकण्टकाञ्चीचकवेणुवेत्रवत् विशालगुल्मं प्ररुजन् वनस्पतीन् यन्गन्धमात्राद्धरयो गजेन्द्र व्याघ्राधयो व्यालमृगासखङ्गाः महोरगश्चापि भयाद्रवन्ति सगौरकृष्णा सरभाश्च मर्यः वृकावराः महिषर्क्षशल्या गोपुच्छशाला वृकमर्कटाश्च अन्यत्र क्षुद्रा हरिणा शशादयश्चरन्त्यभीता वदनुग्रहेण सघर्मतप्तः करभिः करेणुर्भिवृत्तो मदच्युत्कलभैरनुद्रुतः गिरिं गरिम्ना परितः प्रकम्पयन् निसेव्यमाणो लिकुलेर्मदाशने सरोनिलं पङ्कजरेणुरूषितं जिघ्रन् विदूरान्मदविप्पलेक्षणः वृतः स्वयूथेन दृशार्दितेन तत् सरोवराभ्यासमथागमद्रुतम् विगाह्य तस्मिन्नमृताम्बुनिर्मलं हेमारविन्दोत्पलरेणुवासितम् पपौनिकामं निजपुष्करोद्धृतम् आत्मानमद्भि स्नपयन् कतक्लमः स्वपुष्करेणोद्धृतशीकराम्बुभिर्निपाययन् सन्नपयन्यथा गृहे घृणीकरेणुः कलभांश्च दुर्मदो नाष्टश्च कृच्छं कृपणो जयमायया तं तत्र कश्चिन्निपदेव चोदितो ग्राहो बलीयाश्चरणेरुसाग्रहेत् यत्रिच्छयेवं व्यसनं गतो गजो यथा बलं सोऽतिबलो विचक्रमे तथा तुरं यूथपतिं करेण वो विकृष्यमाणं तरसा बलीयसा विचुक्रुशुर्दीनधियो परे गजः पार्षणग्रहास्तारयितुं न चाशकन् नियुध्यतोरेवमिभेन्द्रनक्रयोर्विकर्षतोरन्तरतो बहिर्मिथ समासहस्रं व्यगमन्महीपते सप्राणयोश्चित्रममन् सतामराः ततो गजेन्द्रस्य मनोबलोजसां कालेन दीर्घेण महानभूद्व्ययः विकृष्यमाणस्य जले वसीदतो विपर्ययो भूत सकलं जलौकसः
इत्थं गजेन्द्रः स यदापसङ्कटं प्राणस्य देहि विवशो यदृच्छया अपारयन्नात्मविमोक्षणे चिरं दध्यामिमं बुद्धिमथाभ्यपद्यत नमामि मे ज्ञातय आतुरं गजा कुतः करिण्यः प्रभवन्ति मोचितुं ग्राहेण पाशेन विधातुरावृतो प्यहं च तं यामि परं परायणं यः कश्चनेशो बलिनोऽन्तको रगात् प्रचण्डवेगादविधावतो भृशं भीतं प्रपन्नं परिपाति यद्भयान् मृत्युः प्रधावत्यरणं तमीमहि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे मन्वन्तरानुवर्णने गजेन्द्रोपाख्याने द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्रागजन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यदश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनीदं निजमाययार्पितं क्वचित् विभातं क्वच तत्तिरोहितम् अद्विद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसौ लोकेषु कालेषु च सर्वहेतुषु तस्मात्तदासीत् गहनं गम्भीरं यस्तस्य पारेऽभिविराजते विभु न यस्य देवा ऋषयः पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु द्विदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदा भासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महाण्डवाय नमोपवर्गाय परायणाय गुणारणिच्छन्ननिषुत्मपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत
प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु सक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तामभीश्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाञ्छन्ति ये वै भगवत्प्रपन्ना अत्युद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्ना तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यश्च ब्रह्मादयो देवा वेदालोकाश्चराचरा नामरूपविभेदेन फल्ग्या च कलया कृतः यथार्चिषोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान् यसकृत्स्वरोचिष तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गाः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्ढो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेष जिजीविषे नाम मिहामुया किमन् अन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदशं विश्वात्मा ममजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदयोगविभाविते योगिनो यं प्रपश्यन्ते योगेशं तनतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणां मनवाप्यवर्त्मने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमाना नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजय सह संस्तुवद्भिः छन्दोमयेन गरुणेन सुमह्यमानस् चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्र सोऽन्तः सरश्शुरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्मतिहरिं खच उपात्त चक्रम् उत्क्षिप्य शाम्बुजकरं गिरमाह कृच्छ्रान् नारायणाखिल गुरो भगवन् नमस्ते तं वीक्ष्य पीडितिमज सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमुचदो स्त्रियाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 8 स्कन्धे गजेन्द्रमोक्षणे 3योऽध्यायः। अथ 4थोऽध्यायः। श्रीशुक उवाच
तदा देवर्षि गन्धर्वा ब्रह्मेशान पुरोगमाः मुमुचुः कुसुमासारम् शंसन्तः कर्म तद्धरेः नेदुर्दुन्दुभयो दिव्या गन्धर्वानुनृतुर्जगुः ऋषयश्चारणा सिद्धास्तुष्टुवुः पुरुषोत्तमम् योऽसौ ग्राहस वै सद्यः परमाश्चर्यरूपधृक् मुक्तो देवलसापेन भूहुर्गन्धर्वसत्तमः प्रणम्य शिरसाधीश मुत्तं श्लोकमव्ययम् अगायत यशोधाम कीर्तन्यगुणसत्कथम् सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्यताम् लोकस्य पश्यतो लोकम् स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शात् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपम् पीतवासाश्चतुर्भुजः स वै पूर्वभूद्राजा पाण्ड्यो द्रविडसत्तमः इन्द्रद्युम्न इति ख्यातो विष्णुव्रतपरायणः स एकदा राधनकाल आत्मवान् गृहीतमौनव्रत ईश्वरं हरिं जटाधरस्तापस आप्लुतोच्युतं समर्चयामास कुलाचलाश्रमः यदृच्छया तत्र महायसा मुनिः समागमच्छिष्यगणे परिश्रितः तं वीक्ष्य तूष्णीमकृतार्हणादिकं रहस्युपासेन मृषिश्चुकोपः तस्मा इमं शापमदादसाधु रयं दुरात्मा कृतबुद्धिरद्य विप्रावमन्ता विशतां तमोन्धं यथा गजस्तब्धमति स एव श्रीशुक उवाच एवं सप्त्वा गतोऽगस्त्य भगवान् नृपसानुगः इन्द्रद्युम्नोऽपि राजर्षे दिष्टं तदुपधारयन् आपन्न कौञ्जरिं योनिम् आत्मस्मृति विनाशिनीं हर्यर्चनानुभावेन यद्गजत्वेऽप्यनुस्मृतिः एवं विमोक्ष गजयूथपमब्जनाभस्तेनापि पार्षदगतिं गमितेन युक्तः गन्धर्वसिद्धविबुधैरुपगीयमान कर्माद्भुतं स्वभवनं गरुडासनोगात् एतन्महाराज त्वरेरितो मया कृष्णानुभावो गजराजमोक्षणं स्वर्गं यशस्यं कलिकल्मषापहं दुःस्वप्ननाशं कुरु वर्य शृण्वताम् यथानुकीर्तयन्तेच्छ श्रेयस्कामा द्विजातयः शुचयः प्रातरुत्थाय दुःस्वप्नाद्युपशान्तये इदमाह हरिः प्रीतो गजेन्द्रं कुरु सत्तम शृण्वतां सर्वभूतानां सर्वभूतमयो विभुः श्रीभगवानुवाच ये मां त्वां च सरश्चेदं गिरिकन्दरकाननं वेत्रकीचकवेणूनां गुल्मनीसुरपादपान् शृङ्गाणिमानि धिष्ण्यानि ब्रह्मणो मे शिवस्य च क्षीरोदम्य प्रियं धाम श्वेतद्वीपं च भास्वरम् श्रीवत्सं कौस्तुभं मालां गदां कौमोदकीं मम सुदर्शनं पाञ्चजन्यं सुपर्णं पतगेश्वरं शेषं च मत्कलां सूक्ष्मां श्रियं देवीं मदाश्रयां ब्रह्माणं नारदं ऋषिं भवं प्रह्लादमेव च मत्स्यकूर्मवराहाद्यैर्वतारः कृतानि मे कर्माण्यनन्तपुण्यानि सूर्यं सोमं हुताशनं प्रणवं सत्यमव्यक्तं गोविप्रान् धर्ममव्ययं दाक्षायणीर्धर्मपत्निः सोमकश्यपयोरपि
गंगां सरस्वतीं नन्दां कालिन्दीं सितवारिणम् ध्रुवं ब्रह्मर्षीन् सप्त पुण्यश्लोकाश्च मानवान् उत्थाय पररात्रान्ते प्रयतः सुसमाहिताः स्मरन्ति मम रूपाणि मुच्यन्ते येन शोखिलात् ये मां स्तुवन्त्यनेनाङ्ग प्रतिबुध्यनिशात्यये तेषां प्राणात्यये चाहं ददामि विमलां मतिं। श्रीशुक उवाच इत्यादिश्य ऋषिकेशः प्रद्माय जलजोत्तमम् हर्षयन् विबुधानीकम् आरुरोह खगाधिपम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे गजेन्द्रमोक्षणं नाम चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः। श्रीशुक उवाच राजन्नुदितमेतत्ते हरेः कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवतं त्वन्तरं शृणु। पञ्चमो रैवतो नाम मनुस्तामससोदरः बले विद्यान्दयस्तस्य सुता अर्जुनपूर्वकाः विभुरिन्द्रः सुरगणा राजन्भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाह्वादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठे सुरसत्तमे तयोः स्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं वैकुण्ठः कल्पितो येन लोको लोकनमस्कृतः रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया तस्यानुभावः कथितो गुणश्च परमोदयाः भौमान् रेणुन् सविममे यो विष्णोर्वर्णयेद्गुणान् षठश्च चक्षुषः पुत्रश्चाक्षुषो नाम वैमनुः पुरुषसद्युम्न प्रमुखाश्चाक्षुषात्मजाः इन्द्रो मन्त्रधुमस्तत्र देवा आप्यादयो गणाः मुनयस्तत्र वैराजन् हविस्मद्विरकादयः तत्रापि देवः सम्भूत्यां वैराजस्याभवत्सुतः अजितो नाम भगवान् शेन जगतः पतिः पयोधिं येन निर्मथ्य सुराणां साधिता सुधा भ्रममाणोऽम्भसि धृतः कूर्मरूपेण मन्दरः राजोवाच यथा भगवता ब्रह्मन् मथिता क्षीरसागरः यदर्थं वा यतश्चाद्रें दधाराम्बुचरात्मना यथा मृतं सुरैः प्राप्तं किञ्चनान्यदभवत्ततः एतत् भगवतः कर्म वदस्व परमाद्भुतं त्वया सङ्कथ्यमानेन महिम्ना सात्वतां पतेः नातितृप्यति मे चित्तं सुचिरं तापतापितं। सूत उवाच सम्पृष्टो भगवानेव द्वैपायनसुतो द्विजाः अभिनन्द्य हरेर्वीर्यम् अभ्याचष्टुं प्रचक्रमे। श्रीशुक उवाच यदा युद्धेर्सुरैर्देवा बाध्यमानः शितायुधे गता शवो निपतिता नोस्तिष्ठेरन् स्म भूयसः यदा दुर्वाससः शापात् सेन्द्रालोकास्त्रयो नृप निःश्रीकाश्चाभमस्तत्र नेषु ऋज्यादयः क्रियाः निशाम्यैतत्सुरगणा महेन्द्रवरुणादयः नाद्य गच्छन् स्वयं मैत्रैर्मन्त्रयन्तो विनिश्चय ततो ब्रह्मसभां जग्मुर्मेरो मूर्धनि सर्वशः सर्वं विज्ञापयाञ्चक्रुः प्रणतः परमेष्ठिने स विलोक्येन्द्रवाग्वादीन् निसत्त्वान् विगतप्रभान् लोकानामङ्गलप्रायान् सुरान् यथा विभुः समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्फुल्लवदनो देवान् स भगवान् परः अहं भवो यूयमथो सुरादयो
मनुष्यतिर्यद्रुमघर्मजातय यास्यावतान्द्रा शकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययम् न यस्य वध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्ष अथापि सर्गस्थितिसंयमार्थम् धत्ते रजः सत्त्वतमांशिकाले अयं च तस्य स्थितिपालनक्षणः सत्त्वं जुषाणस्य भवाय देहिनाम् तस्माद्व्रजामः शरणं जगद्गुरुं स्वानं स नो धास्यति शंसुरप्रियः। श्रीशुक उवाच इत्याभास्य सुरान्वेधः सह देवैररिन्दम अजितस्य पदं साक्षात् जगामत्तमसः परम् तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रूत देवीभिर्गिर्भिस्त्ववहितेन्द्रियः। ब्रह्मोवाच अविक्रियं सत्यमनन्तमाद्यं गुहाशयं निष्कलमप्रतर्क्यं मनोग्रयानं वचसा निरोक्तं नमामहे देववरं वरेण्यं विपश्चितं प्राणमनोधियात्मनाम् अर्थेन्द्रियाभासमनिद्रमव्रणम् छायातपो यत्र न गृध्रपक्षो तमक्षरं खं त्रियुगं व्रजामहे अजस्य चक्रं त्वजयेर्यमाणं मनोमयं पञ्चदशारमाशु तृणाभिविद्युच्चलमष्टनेमि यदक्षमाहुस्तममृतं प्रपद्ये यः एकवर्णं तमसः परं तद्लोकमव्यक्तमनन्तपारम् आसाचकारोपसुपर्णमेनम् उपासते योगरथेन धीराः न तस्य कश्चातिति तर्ति मायां यया जनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमाम भूतेषु समं चरन्तम् इमे वयं यत्प्रिययैव तन्वा सत्त्वेन श्रेष्ठा बहिरन्तरावे गतिं न सूक्ष्मा मृषयश्च विद्महे कृतोऽसुराद्या इतरप्रधाना पादो महीयं स्वकृतेव यस्य चतुर्विधो यत्र हि भूतसर्ग स वै महापुरुष आत्मतन्त्रः प्रसीदतां ब्रह्म महाविभूतिः अम्भस्तु यद्रेत उदारवीर्यं सिन्ध्यन्ति जीवन्त्युत वर्धमाना लोकास्त्रयोथाखिललोकपाला प्रसीदतां ब्रह्म महाविभूतिः सोमं मनो यस्य समामनन्ति दिवौकसां वैवलमन्द आयो ईशो नगानां प्रजानां प्रसीदतां न स महाविभूतिः अग्निर्मुखं यस्य सुजातवेदः जातक्रियाकाण्डनिमित्तजन्मा अन्तः समुद्रेऽनुपचन् स्वधातून् प्रसीदतां नः सह महाविभूतिः यच्चक्षुरासीततरणिर्देवयानं त्रयीमयो ब्रह्मण एष धिष्ण्यम् द्वारं च मुक्तेरमितं च मृत्युः प्रसीदतां नः स महाविभूतिः प्राणादभूदयस्य चराचराणां प्राणः सहो बलमोजश्च वायुः
अन्वास्म सम्राजमिवानुगावयम् प्रसीदतां न स महाविभूतिः क्षोत्राद्दिशो यस्य हृदश्च खानि प्रजज्ञिरेखं पुरुषस्य नाभ्या प्राणेन्द्रियात्माशु शरीरकेतं प्रसीदतां नः स महाविभूतिः बलान् महेन्द्रिस्त्रिदशः प्रसादान् मन्योर्गिरीशो धिषणाद्विरिञ्च हेभ्यश्च छन्दाश्रिषयो मिढ्रतः कः प्रसीदतां नः स महाविभूतिः श्रीर्वक्षसः पितरश्छायया सन् धर्मस्तनादितरः पृष्ठतो भूत द्योर्यस्य शीर्ष्णोर्पसरसो विहारात् प्रसीदतां नः स महाविभूतिः विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्य आसीद्भुजयोर्बलं च उर्वो विडो जोङ्घ्रिरवेदशूद्रो प्रसीदतां नः स महाविभूतिः लोभोधरात् प्रीतिरुपर्यभूतद्युतिर्नस्तः पशभ्यः स्पर्शेन कामः ध्रुवोर्यमः पक्ष्मभवस्तु कालः प्रसीदतां नः स महाविभूतिः द्रव्यं वयः कर्म गुणान् विशेषं यद्योगमायापिहितान् वदन्ति यद्दुर्विभाव्यं प्रबुधापबाधं प्रसीदतां नः स महाविभूतिः नमोऽस्तु तस्मा उपशान्तशक्तये स्वाराज्यलाभा प्रतिपूरितात्मने गुणेषु माया रचितेषु वृत्तिभिर्न सज्जमानाय नभस्वदूतये सत्वं नो दर्शयात्मानं नमस्कृत्कर्णगोचरं प्रपन्नानां ददृक्षूणां संस्मितं ते मुखाम्बुजम् तैस्तै स्वेच्छाधृते रूपः काले काले स्वयं विभो कर्म दुर्विषहं यन्न भगवांस्तत्करोति हि क्लेशभुर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्तानां न तथैवार्पितं त्वयि नावमः कर्मकल्पोऽपि विफलायेश्वरार्पितः कल्पते पुरुषस्येष स ह्यात्मा दयितो हितः यथा हि स्कन्धशाखानां तरोर्मूलावसेचन एवमाराधनं विष्णोः सर्वेषामात्मनश्च हि नमस्तुभ्यमनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्वस्थाय च साम्प्रतम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 8 स्कन्धे अमृतमथने 5मोऽध्यायः। अथ 6ठोऽध्यायः। श्रीशुक उवाच एवं स्तुतः सुरगणेन भगवान् हरिरीश्वरः तेषामाविर्भूद्राजन् सहस्रार्कोदयद्युतिः तेनैव महसा सर्वे देवः प्रतिहते क्षणाः नापश्यन्यखं दिशः क्षोणिमात्मानं च कुतो विभुं विरिञ्चो भगवान् दृष्ट्वा सह सर्वैणतां तनुं स्वच्छं मरकतश्यामं कञ्जगर्भारुणेक्षणां तप्तहेमावदातेन लसत्कौशेयवाससा प्रसन्नचारु सर्वाङ्गीं सुमुखीं सुन्दरभ्रुवं महामणिकिरीटेन केयूराभ्यं च भूषितां कर्णाभरणनिर्भात कपोलश्रीमुखाम्बुजां काञ्चीकलापवलय हारनूपुरशोभितां कौस्तुभाभरणां लक्ष्मीं बिभ्रतीं वनमालिनीं सुदर्शनादिभिः स्वास्त्रैर्मूर्तिर्मद्भिरुपासिता तुष्टावदेव प्रवरः स शर्वः पुरुषं परं सर्वामर्गणः शाकं सर्वाङ्गैरवनिं गतेः
ब्रह्मोवाच अजातजन्मस्थितिसंयमाय गुणाय निर्वाणसुखाणवाय अणोरणिम्ने परिगण्यधाम्ने महानुभावाय नमो नमस्ते। रूपं तवैतत् पुरुषर्षभेद्यम् श्रेयोर्तिभिर्वैदिकतान्त्रिकेण योगेन धात सहस्रलोकान् पश्याम्यमुस्मिन् नुह विश्वमूर्तौ। त्वय्यग्र आसीत् त्वयि मध्य आसीत् त्वयन्त आसीदिमात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यम् घटस्य मित्स्नेव परस्मात् त्वं माययात्माश्रयया स्वयेदम् निर्माय विश्वं तदनुप्रविष्टः। पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवायेऽप्यगुणं विपश्चितः। यथाग्निमेधस्य मृतं च गोषु भुव्यन्नमं बुद्ध्यमने च वृत्तिम् योगैर्मनुष्या अधियन्ति हि त्वां गुणेषु बुद्ध्या कवयो वदन्ति। त्वं वयं नाथ सुमुज्जहीनां सरोजना भाति चिरेप्सितार्थम् दृष्ट्वा गता निवृत्तिमद्य सर्वे गजादवार्ता इव गाङ्गमम्भः। सत्वं विधिस्वाखिललोकपाल वयं यदार्थास्तव पादमूलम् समागतास्ते बहिरन्तरात्मन् किं वान्यवेज्ञाप्यमशेषसाक्षिणा। अहं गिरिस्त्रश्च सुरादयो ये दक्षादयोऽग्नेरिव केतवस्ते किं वा विदामेश पृथक् विभाता विधस्त्वषण्णो द्विजदेवमन्त्रम्। श्रीशुक उवाच एवं विरञ्चादिविरेडितस्तत् विज्ञाय तेषां हृदयं तथैव जगादजीमूत गभीरया गिरा बद्धाञ्जलीन् संवृत सर्वकारकान्। एक एवेश्वरस्तस्मिन् सुरकार्ये सुरेश्वरः विहर्तु कामस्तानाः समुद्रोन्मथनादिभिः। श्रीभगवानुवाच हन्त ब्रह्मन्नहो शम्भो हे देवा मम भाषितम् शृणुता बहिताः सर्वे श्रेयो स्यात् यथासुराः। यातदानवदेते यस्तावत् सन्धिर्विधीयताम् काले नाहुघृतेस्तैर्या यावत् वो भव आत्मनः। अर्योऽपि हि सन्धेयाः सति कार्यार्थगौरवे अहिमूषकवदेवा ह्यर्थस्य पदवीं गते अमृतोत्पादने यत्नः क्रियतामविलम्बित। यस्य पीतस्य वैजन्तुर्मृत्युर्गस्तो मरो भवेत् क्षिप्त्वा क्षीरो दधौ सर्वा विरुतृणलतौषधिः। मन्थानां मन्दरं कृत्वा नेत्रं कृत्वा तु वासुकिम् सहायेन मया देव निर्मन्थध्वमतन्द्रिता क्लेशभाजो भविष्यन्ति दैत्या यूयं फलग्रहा। यूयं तदनुमोदध्वं यदिच्छन्त्यसुरासुराः न संरम्भेण सिद्ध्यन्ते सर्वेऽर्था सान्त्वया यथा। न भेतव्यं कालकूटात् विषाज्जलधि सम्भवात् लोभः कार्यो न वो जातो रोषः कामस्तु वस्तुषु। श्रीशुक उवाच इति देवान् समादिश्य भगवान् पुरुषोत्तमः तेषामन्तरदधे राजन् स्वच्छन्दगतिरीश्वरः। अथ तस्मै भगवते नमस्कृत्य पितामह भवश्च जग्मतो स्वं स्वं धामोपेयुर्बलिं शूराः। दृष्ट्वा ऋन्नप्यसंयातान्
जातक्षोभान् स्वनायकान् न्यसेदद्दैत्यराश्लोक्यः सन्धिविग्रहकालवेत् ते वैरोचनिमासीनं गुप्तं चासुरयूथपये श्रिया परमया जुष्टं जिताशेषमुपागमन् महेन्द्रः स लक्ष्ण्या वाचा शान्तयित्या महामतिः अभ्यभाषत तत्सर्वं शिक्षितं पुरुषोत्तमात् तदरोचत दैत्यस्य तन्त्राण्ये ये सुराधिपाः संबरोरिष्टनेमिश्च ये चे त्रिपुरवासिनः ततो देवासुरा कृत्वा संविदं कृतसौहृदा उद्यमं परमं चक्रुर्मृतार्थे परन्तप ततस्ते मन्दरगिरि मोजसोत्पाट्य दुर्मदाः नदन्त उदधिं निन्युः शक्तः परिघबाहवः दूरभारोद्वहर्श्रान्ता शक्रवैरोचनादयः अपारयन्तस्तम्बोढुं विवशा विजहुपथे निपन्तस्गिरिस्तत्र बहूनमरदानवान्